ओम श्री परमात्मने नमः। अथ चतुर्थोऽध्याय। श्रीशुकुवाच। बहिरन्तः पुराद्वारा सर्वा पूर्वदावृताः ततो बालध्वनिं श्रुत्वा गृहपाला समुत्थिताः। ते तु तूर्णम् उपृज्य देवक्या गर्भजन्म तत् आचक्रुर्भोजराजाय यदुद्विग्नः प्रतीक्षते। स तल्पात्तूर्णमुत्थाय कालोऽयमिति विह्वलः सूतिगृहमगात् तूर्णं प्रस्खलन्मुक्तमूर्धजा। तमाह भ्रातरं देवी कृपया करुणं सती स्नुषेयं तु कल्याणं स्त्रियं मां हन्तुमर्हसि। बहु हिंसिता भ्राता शिशुवा पावकोपमा त्वया दैव निसृष्टेन पुत्रिकैका प्रदीयताम्। नन्वहं ते ह्यवरजां दीना हत्सुता प्रभो दातुमर्हसि मन्दायाम् अङ्गे मां चरमां प्रजां। श्रीशुकुवाच। उपगुह्यात्मजामेवं रुदत्या दीनदीनवत् याचितस्तां विनिर्वक्ष्य हस्तादाक्षिच्छदे खल तां गृहीत्वा चरणयोर्जातमात्रां शशोषुताम् अपोतयच्छिलाभृष्टे स्वार्थोन्मूलितसौहृदा। सा तद्दस्ताद् समुत्पद्य सद्यो देवं वरं गता अदृश्यतानुजा विष्णु सायुधाष्टमहाभुजा। दिव्यस्त्रगम्बरालेपरत्नाभरणभूषिता धनुशूलेषु चर्मासि शङ्खचक्रगदाधरा। सिद्धचारणगन्धर्वरप्सरा किन्नरोरगैः उवावृतोर्बलभिः स्तूयमानेदमब्रवीत्। किं मया हतया मन्दजाता खलु तमान्तकृत् यत्र का वा पूर्वशत्रुर्मां हिंसीः कृपणान् वृथा। इति प्रभास्यं तं देवी माया भगवती भुवि बहूनां निकेतेषु बहुनामा बभूवा। तया विहितमाकर्णं कंसा परं विस्मिता देवकी वसुदेवं च विमुच्य प्रसृतो ब्रवीत्। अहो भगिन्यहो भामो मया वां बत पापमना पुरुषादिवापत्यं बहवो हिंसताः सुता। सा त्वं त्यक्तकारुण्यस्तक्तज्ञातिसुहृत्खला कालोकान् वै गमिष्यामि ब्रह्मैव मृतश्वसन्। दैवमप्यनृतं व्यक्तिं न मर्त्या एव केवलं यद्विस्रम्भादहं पापा स्वसु निर्हतवाञ्छिसून्। मा शोचतं महाभागावात्मजान् सुकृतं भुजा जन्तवो न सदैकत्र दैवाधीना सदा सते। भुवि भौमानि भूतानि यथा यान्ति पयान्ति च नायमात्मा तथैतेषु विपर्येति यथैव भूः। यथा नेमं विदो भेदो यत आत्मविपर्यया देहयोगवियोगौ च संसृतिर्न निवर्तते। तस्मात् भद्रेषु तनयान् मया व्यापादितानपि मानुषोच यथा सर्वं स्वकृतं विन्दते वसा। यावद्धतोऽस्मि हन्तास्मृति आत्मानं मन्यते सुदृक् तावदभिमानज्ञो बाध्यबाधः कत्तामियात्। क्षमध्वं मम दौरात्यं साधवो दीनवत्सला इत्याश्रुमुखा पादौ श्याला श्वश्रो रथा गृहीत्। मोचयामास निगडाद विश्रब्धा कन्यका गिरा देवकीं वसुसुतं च दर्शयन्यात्मसौहृदं। भ्रातुसमनुत्तप्तस्य क्षान्त्वा रोषं च देवकी विसृजत वसुदेवस्य प्रहस्य तमुवाचः। एवमेतन्महाभाग यथा वदसि देहिनाम् अज्ञानप्रवाहदि स्वपरेति विधायता। शोकहर्षभयद्वेषो लोभमोहमदान्विताः मिथो घ्नतं च न पश्यन्ति भावैर्भावं पृथग्दृशा। श्रीशुकुवाच। कंसेवं प्रसन्नाभ्यां विशुद्धं प्रतिभासिताः देवकी वसुदेवाभ्यामनुज्ञातो विशद्गृहं। तस्यां रात्रं व्यतीतायां कंस आहुः मन्त्रिणा त्याप्यम् आचष्ट तत्सर्वं यदुक्तं योगनिन्द्रया। आकर्ण्य भर्तुर्गदितं तमूचुर्देव शत्रवा देवान् प्रतिकृतामर्षा दैत्ययानातिकोविदाः। एवं चेतरिभोजेन्द्रपुरग्रामो व्रजादिषु अनिर्दर्शान् निर्दंसान् हनिष्यामोऽद्य वै शिशून्।
किमुद्यै मे करिष्यन्ति देवाः समरवीरवा नित्यमुद्विग्नमनसो जागोषैर्धनुषस्तव अस्यस्तस्ते सर्वरात्रिर्हन्यमाना समन्तता जिजीव सजुत्सृज्य पलायन् पराययु केचित् प्राञ्जलयो दीना न्यस्तशस्त्रादिवौकशा मुक्तकच्छिखा केचित् भीता स्मृतिवादिना न त्वं विस्मृतशस्त्रास्त्रान् विरथान् वै संवृतान् अन्यस्यासक्तविमुखान् भग्नशापान् युध्यता किं क्षेमसूरैर्विविधैर्संयुगविकथनैरहोजुषाहि किं हरिणासम्मुनावनौकसा किमेन्द्राळल्पवीर्येण ब्राह्मणा वा तपस्यता तथापि देवा सा पत्न्यान्नोपेक्षा इति मन्महे ततस्तन्मूलखनने नियुङ्क्ष्वास्माननुव्रतान् यथा मोऽयङ्गे समुपेक्षितो नृभिर्न शक्यते रूढपदिश्चिकित्सुतम् यथेन्द्रियग्राम उपेक्षिस्तथा रिपुर्महान् बलधबलो न चाल्यते मूलं विष्णुर्देवानां यतधर्मसनातनः तस्य च ब्रह्मभोगो विप्रास्तपो यज्ञा स दक्षिणाः तस्मात् सर्वात्मना राजन् ब्रह्मणान् ब्रह्मवादिनः तपस्विनो यज्ञशीलान् गास्यन्मोहविर्दुघाः विप्रागावस्य वेदास्तपः सत्यं दमः क्षमा श्रद्धा दया तितिक्षा च कृतवस्य हरेस्तनु स हि सर्वसुराध्यक्षो असुरहृदयगुहाशया तन्मूला देवता सर्वासेश्वरा सचतुर्मुखा अहं वै तद्वधोपायो यदृषीणां विहिंसनं श्रीशुकुवाच एवं दुर्मतिभिः कंसा सा समन्त्रं दुर्मति ब्रह्महिंसां हितं मेने कालपाशावृतोऽसुरा सन्निध्यस्य साधुलोकस्य कदने कदनप्रियान् कामरूपधरान् दिक्षु दानवान् ग्रामाविशत् ते वै रजा प्रकृतयस्तमसा मूढचेतसा सतां विद्वेषमाचेरुरादागतमृत्यवा आयुश्रियं यशो धर्मं लोकानाशिसेव च हन्तिं श्रेयांसि सर्वाणि पुंसो महदतिक्रमा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे चतुर्थोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ पंचमोऽध्यायः। श्रीशुकुवाच नन्दस्य त्वात्मजोत्पन्ने जाता लादो महामना आहूय विप्रान् वेदज्ञानस्नाता शुचिरलङ्कृता वाचयित्वा स्वस्त्यनं जातकर्मात्मजस्य वै कारयामास विधिवत् पितृदेवार्चनं तथा धेनूनां नियुते प्रादाद् विप्रेभ्यः समलङ्कृते तिलादीन् सप्तरत्नौघसात्कौम्भाम्बरावृतान् कालेन स्नानशौचाभ्यां संस्कारस्तपसेज्यया शुद्ध्यन्ति दाने सन्तुष्ट्या द्राव्यात्मात्मविद्यया सौमङ्गलगिरो विप्रासूतमागधवन्दिना गायकास्य जगुननेतुर्भैर्यो दुन्दुभयो मुहुः व्रजा संमृष्टसंसिक्तिर्द्वाराजिर्गृहान्तरा चित्रध्वजपताकास्त्रकचैलपल्लवतोरणैः गावो वृषावत्सतरा हरिद्रा तैलरूषिताः विचित्रधातुर्वस्त्रकाञ्चनमालिनः महार्वस्त्रावरणकञ्चुकोष्णीशभूषिताः गोपाः समाययुराजन्नानोपान्यनपाणया गोप्याश्चाकर्ण्यमुदिता यशोदाया सुतोद्भवम् आत्मानं भूषयाञ्चक्रुवस्त्राकल्पाञ्जनादिभिः नवकुङ्कुमकिञ्जल्कमुखपङ्कजभूतया बलविस्त्वरितं जग्मु पृथुश्रोण्यंश्चलत्कुचाः गोप्याश्रुमुष्टिमणिकुण्डलनिष्कण्ठ्यश्चित्राम्बरा पतिशिखाश्रुतमाल्यवर्षानन्दालयं सबलया व्रजतीर्विदेशुर्व्यालोलकुण्डलपयोधरहारशोभा ताशिषा प्रयुञ्जाना शिरं पाहीति बालके हरिद्राचूर्णतैलाद्विषिञ्चन्तो जनन्मुञ्जगुः अवाद्यन्त विचित्राणि वादित्राणि महोत्सवे कृष्णे विश्वेश्वरे नन्ते नन्दस्य व्रजमागते गोपा परस्परं हृष्टा दधिक्षीरे घृताम्बुभिः आशिषन्तो विलिम्पन्तो नवनीतस्य चिक्षुः
नन्दो महामनास्तेभ्यो वास्वलङ्कारगोधनं सूतमागतवन्दिभ्यो ये अन्ये विद्योऽपि जीविनः तैस्तैकामैर्दीनात्मा यथोचितमभूज्यद् विष्णोराराधनार्थाय सुपुत्रसुदयाय च रोहिणी च महाभागा नन्दगोपाभिनन्दिता विचरते दिव्यावासास्त्रकण्ठाभरणभूषिता ततारभ्य नन्दस्य व्रजा सर्वसमिद्यमान् हरिर्निवासात्मगुणैरसा रमां क्रीडमभून् नृप गोपान् गोकुलरक्षायां निरूप्य मथुरां गता नन्दा कंसस्य वार्षिक्यं करं दातुं कुरुद्वः वसुदेव उपसृत्य भ्रातरं नन्दमागतं ज्ञात्वा दत्तकरं राज्ञेयौ तदवमोचनम् तं दृष्ट्वा सहसोत्थाय देहाप्राणमिवागतं प्रीता प्रियतमं दोर्भ्यास स्वजे प्रेमविह्वला पूजिता सुखमासीना पृष्ट्वा नामयमादृता प्रसक्तिधिः स्वात्मजयोरिदमाभिसाम्पते दिष्ट्या भ्राता प्रवेशइदानीं प्रजस्यते प्रजाया स निवृत्तस्य प्रजायत समपद्यत दृष्ट्या संसारचक्रे अस्मिन् वर्तमाना पुनर्भवः उपलब्धो भवानद्य दुर्लभं प्रियदर्शनं नैकत्र प्रियसंवासा सुहृदां चित्रकर्मणाम् ओघेन विहुमानानां प्लवानां स्रोतसो यथा कश्चित्पसभ्यं निरुजं भूर्यम्बुर्तृणविरुधं बृहद्वनं तदधुना यत्रासेतं श्रुवद्व्रता भ्रातर्मम सुता कञ्चिन्मात्रा सा भवद्वजेता तं भवन्तं मन्वानो भवद्भ्यामुपलालिता स्त्रीवर्गो सुहृदो ह्यानुभाविता न तेषु क्लिशमानेषु त्रिवर्गो रथाय कल्पते। नन्दुवाच अहो ते देवकी पुत्रा कंसेन बहवो हता एका वसिष्ठा वरजा कन्या सापि दिवं गता नूनं दृष्टनिष्ठो अयं दृष्टपरमो जनः अदृष्टमात्मानस्तत्त्वं यो वेद न समुह्यति। वसुदेव उवाच करो वै वार्षिको दत्तो रागे दृष्टा वयं च वः नेहं स्थेयं बहुदितं सन्त्युत्पाताश्च गोकुले। श्रीशुकुवाच इति नन्दादयो गोपा प्रोक्तास्ते सौरिणाययो अनोभिर्नडुदुक्तैस्तमनुज्ञाप्य गोकुलम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे नंदवसुदेव संगमो नाम पंचमो अध्यायः। बोले वृंदावन बिहारी लाल जी की जय। षष्ठो अध्याय। श्रीशुकुवाच नन्दापतिवचः सौरेण मृषेति विचिन्तयन् हरिं जगाम शरणमुत्पातागमसंहिता कंसेन प्रहिता घोरा पूतना बालघातिनी शिशुंसार निघ्नन्ति पुरग्रामो प्रजादिषु न यत्र श्रवणादीनि रक्षोघ्नानि स्वकर्मसु कुर्वन्ति सात्वतां भर्तुर्यार्थधान्यस्य तत्र हि साख्येशरेकदोत्पेत्य पूतनानन्दगोकुलं योषिता मायात्मानं प्राविशत कामचारिणी तां केशबन्धव्यक्तिसक्तमल्लिकां बृहन्नितं वस्तनकृच्छमध्यमां सुवाससंकम्पितकर्णभूषणतिशोलसन्तकुन्तलमण्डिताननां वल्गुस्मितापाङ्गविसर्गवीक्षितैर्मनोहरन्तीं बतीं वनितां व्रजौकसाम् अमंसताम्भोजकरेण रूपिणीं गोप्याः स्त्रियं द्रष्टुमिवागतां पतिं बालगृहस्तत्र विचिन्वति शिशून् यदृच्छयानन्दगृहे सदन्तकम् बालं प्रतीक्षणनिजोरुतेजसं ददर्श तल्पेऽग्निमिवाहितं वसि विबुध्यतां बालकमारिका गृहं चराचरात्मास्निमेलिते क्षणा अनन्तमारोपदयङ्कमन्तकं यथोरगं सुप्तं बुद्धिरज्जुधि तां तीक्ष्णचित्तामतिवामचेष्टितां वीक्षान्तराकोशपरिच्छिदाशिवत् वरस्त्रियं तत्प्रभया च दर्शिते निरीक्ष्यमाणे जननीह तिष्ठताम् तस्मिन्निस्तनं दुर्जरवीर्यमुल्बणं घोराङ्गमादाय शिशुर्दधावत्
गाढं कराभ्यां भगवान् प्रपीड्य तत्प्राणैः समैरोषसमन्वितो बिभत् सा मुञ्चालमिति प्रभासिणी निष्पीड्यमानाखिलजीवमर्मणि विवृत्य नेत्रे चरणौ भुजौ मुहाप्रसिन्य गात्रा क्षिपतिरुरोधहा तस्या स्वनेनाति गभीररंहसा सादृर्महीदौस्य चचाल सगृहा रसादिशस्य प्रतिनेदिरे जना पेतुं क्षितौ वज्रनिपातशङ्कया निशाचरितं व्यथितस्तनाव्यसुर्व्यदाय केशान् शरणौ भुजावपि प्रसार्य गोष्ठे निजरूपमास्थिता वज्राहतो वृत्तैवापतन् नृप पद्मानोऽपि तद्देहस्त्रियगभ्युदन्तरद्रुमान् चूर्णयामास राजेन्द्र महदासीदद्भुतम् ईशामात्रोग्रदंष्ट्रांस्यं गिरिकन्दरनासिकं गण्डशैलस्तनं रौद्रं प्रकीर्णारुणमूर्धजम् अन्धकूपो गभीराक्षं पुलिनारोहभीषणं बद्धसेतुभुजोर्वघ्निशून्यतो यरदोदरं सन्ततस्म तद्वीक्ष्य गोपा गोप्यः कलेवरं पूर्वं तु तन्स्वनितभिन्न हृत्कर्णमस्तका बालं च तस्या उरसी क्रीडन्तं कुतो भवम् गोप्यस्तूर्णं समभ्येत्य जगुर्जातसम्भ्रमाः यशोदारोहिणीभ्यां ताः समं बालयस्य सर्वतः रक्षां विदधिरे सम्यग् गोपुक्षे भ्रमणादिभिः गोमूत्रेण स्नापयित्वा पुनर्गोरजसार्वकं रक्षां चक्रुश्च सकृता द्वादशाङ्गेषु नामभिः गोप्या संस्पृष्टसलिलाङ्गेषु करयोः पृथक् न्यस्यात्मन्यस्य बालस्य बीजन्यासमकुर्वत् अव्यादजो अग्निमणिमांस्तव जान्वथोरुयज्ञोच्युतः कटितटं जठरं हयास्या हतकेशवस्त्वदुर ईश इनस्तु कण्ठं विष्णुर्भुजं मुखमुरुक्रमेश्वरः कं चक्रग्रता सह गतो हरिरस्तु पश्चात् त्वत्पार्श्वयोर्धनुरसि मधुहाजनश्च कोणेषु शङ्खम् उर्गाय उपर्युपेन्द्र ताक्षः शितौ हलधरा पुरुषः समन्तात् इन्द्रियाणि ऋषिकेशा प्राणनारायणोऽवतु स्वेददीपपतिश्चित्तं मनो योगेश्वरोऽवतु प्रश्निगर्भस्तु ते बुद्धिमात्मानं भगवान् परा क्रीडन्तं पातु गोविन्दः शयानं पातु माधवा व्रजन्तम् अव्याधवैकुण्ठ आसीनं त्वां श्रियापति भुञ्जानं जगभुग पातु सर्वग्रहभयङ्करा डाकिन्नो यातु धान्यस्य कूष्माण्डायैर्वग्रहाः भूतप्रेतपिशाचाश्च यच्छ रक्षो विनायकाः कोटरा रेवती ज्येष्ठा पूतना मातृकादयः उन्मादाय ह्यपस्मारा देहप्राणेन्द्रियद्रुहा स्वप्नदृष्टा महोत्पाता वृद्धबालगृहाश्रये सर्वे नश्यन्तु मे विष्णुनामग्रहणभैरवा श्रीशुकवाच इति प्रणयबद्धाभिर्गोपीभिर्कृतरक्षणं पाययित्वा स्तनं माता सन्निवेशयदात्मजम् तावन्नन्दादयो गोपा मथुराया व्रजं गता विलोक्य पूतना देहं बभूरति विस्मिता नूनं वतर्षि सञ्जातो योगेशो वा समाससः स एव दृष्टो ह्युत्पातो यदाहानकदुन्दुभिः कलेवरं परशुभिश्चित्वा तत्ते व्रजौकसा दूरे क्षिप्ता अववसो
न्यदहन काष्ठ अधिष्ठितं दैमानस्य देहस्य धूमास्य गुरुसौरभा उत्थिता कृष्ण निर्मुक्तं सपद्याहत पाप्मनः पूतना लोकबालाग्नि राक्षसी रुधिरासना जिङ्घासयापि हरये स्तनं दत्त्वापसद्गतिम् किं पुनः श्रद्धया भक्त्या कृष्णाय परमात्मने यच्छन् प्रियतमं किं नु रक्तास्तन्मातरो यथा पद्भ्या भक्तिहृदिस्थाभ्यां बन्धाभ्यां लोकविन्दवन्दितैः अङ्ग्यं यस्या समाक्रम्य भगवान् पिबतस्तनं यातु धान्यापि स स्वर्गं वाप जननी गतिं कृष्णभुक्तस्तनक्षीरा किं गावो न मातरा पयांसि यासां पिबत पुत्रस्नेहस्नुतान्यलं भगवान् देवकी पुत्रा कैवल्यादखिलप्रदा तासां विरतं कृष्णे कुवर्तीनां सुते क्षणं न पुनः कल्पते राजन् संसारो ज्ञानसम्भवा कटधूमस्य सौरभ्यं वग्राये व्रजौकसा किमिदं कुत एवेति वदन्तो व्रजमाययो ते तत्र वर्णितं गोपय्य पूतनागमनादिगं श्रुत्वा तन्निधनं स्वस्ति शिशोशासनसुविस्मिताः नन्दाः स्वपुत्रमादाय प्रेत्यागतमुदारधि मूर्धन्युपाघ्राय परमां मुदं लेभे कुरुद्वा य एतत्पूतना मोक्षं कृष्णस्यार्वकमद्भुतं शृणुया श्रद्धया मर्त्यो गोविन्दे लभते रतिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे षष्ठोऽध्यायः। बोली वृंदावन बिहारी लाल जी की जय। अथ सप्तमोऽध्याय। राजोवाच येनेनावतारेण भगवान् हरिरीश्वरा करोति कर्णरम्याणि मनोज्ञानि शनः प्रभो यच्छृण्वतोऽपैत्यरतिर्वितृष्णा सत्त्वं स शुध्यत्यतिचिरेण पुंसा भक्तिर्हरौ तत्पुरुषेश सख्यं तदेव हारं वद मन्यसे चेत् अथान्यदपि कृष्णस्य तोकाचरितम् अद्भुतं मानुषं लोकमासाद्य तज्जातिम् अनुरुन्धता श्रीशुकुवाच कदाचिदौत्थानिककौतुकाप्लवे जन्मर्षयोगे समवेतयोषितां वादित्रगीतद्विजमन्त्रवाचकर्षकारसूनोरभिषेचनं सति नन्दस्य पत्नी कृतमञ्जनादिकं विप्रैकृतस्वस्त्वयन् सुपूजितैः अन्यादवासास्त्रगभीष्टधेनुभिः सञ्जातनिद्राक्षमशीशयक्षणैः औत्थानिकौत्सुक्यमना मनस्वनी समागतान् पूजयति व्रजौकसा नैवा शृणोद्वैरुदितं सुतस्य सा रुदन् स्तनार्थी चरणावुदक्षिपत् अधः शयानस शिशोर्नो अल्पकप्रवालमृद्वङ्घ्रिहतं व्यवर्तत विद्वस्तुनानारसकुप्यभाजनं व्यतस्तचक्राक्षविभिन्नकूवरं दृष्ट्वा यशोदा प्रमुखा भजस्त्रिय औत्थानिके कर्मणि या समागता नन्दादयश्चाद्भुतदर्शनाकुला कथं स्वयं वा सकटं विपर्यगात् उचूरव्यवसितमतीन् गोपान् गोपीशबालकाः रुदतानेन पादेन क्षिप्तम् एतन्न संशयः न ते श्रद्धिरे गोपा बालभासितमित्युत अप्रमेयं बलं तस्य बालकस्य न ते विदुरुदन्तं सुतमादाय यशोदाग्रहसंहिता कृतस्वस्त्ययनं विप्रैः सूक्तैस्तन्नमपाययत् पूर्ववत्ति स्थापितं गोपैर्वल्लभिः सपरीक्षितं विप्राहुत्यार्चक्रुर्दर्दक्षतकुशाम्बुभिः ये असूयादृतदम्भेर्ईर्ष्याहिंसामान् विवर्जिता न तेषां सत्यशीलानामाशिषो विफलाकृताः इति बालकमादाय सामर्ग्यजुरुपाग्रतैः जलैः पवित्रौषधिरभिर्सिञ्चद्विजोत्तमैः
वाचयित्वा स्वस्तयन् नन्दगोपा समाहिता हुत्वा चाग्निं द्विजातिभ्यः प्रादादन्यं महागुणम् गावः सर्वगुणोपेता वासास्रगृग्ममालिनी आत्मजा अभ्युदयार्थाय प्रादाते चान्वयुञ्जत विप्रा मन्त्रविदो युक्तास्तैर्या प्रोक्तास्तथा शिषा ता निष्फला भविष्यन्ति न कदाचिदपि स्फुटम् एकदारोहमारूढं लालयन्ती सुतं सती गरिमाणं सुशोर्वूढं न सेहे गिरिकूटवत् भूमौ निधाय तं गोपी विस्मिता भारपीडिता महापुरुषमादग्ध्यो जगतामास कर्मसु दैत्यो नाम्ना तृणावर्ता कंसवृत्त्या प्रणोदिता चक्रवातस्वरूपेण जहारासीनमर्भकम् गोकुलं सर्वमावृण्वन् मुष्णं चक्षुषिरेणुभिरीरयन् सुमहाघोरशब्देन प्रदिशो दिशा मूर्तमभवत् गोष्ठं रजसा तमसावृतं सुतं यशोदा नापश्य तस्मिन्यस्तवती यथा नापश्यत् कश्चनात्मानं परं चापि विमोहिता तृणावर्तनशिष्टाभिः शर्कराभिरुपद्रुता इति खरपवनचक्रपांशुवर्षे सुतपदवीमबलाभिलक्ष्य माता अतिकरुणमनुस्मरस्त्यशोचद् भुवि पतितामृतवत्सका यथा गौ रुदितम् अन्विषम्य तत्र गोप्यो भ्रशमन्नुत्तप्तधियो वष्णुपूर्णमुख्या रुरुदुरुनुपलभ्य नन्दसूनं पवनोपारतपांशुवर्षवेगे तृणावर्ता शान्तरयो वात्यारूपधरो हरन् कृष्णं नभुगतो गन्तुं न शक्नोद भूरिभारवृत् तमस्मानं मन्यमान आत्मानो गुरुमत्तया गले गृहीत उत्त्रष्टुं न शक्नोदद्भुतार्भकम् गलग्रहणनिश्चेष्टो दैत्यो निर्गतलोचनः अव्यक्तरावो न्यपतत् सा बालो व्यसुरव्रजे तमन्तरिक्षात् पतितं शिलायां विशीर्ण सर्वावयवं करालं पुरं यथा रुद्रशरेण विद्धं स्त्रियो रुदत्यो ददृशु समेता प्रदायमात्रे प्रत्रियत्य विस्मिता कृष्णं च तस्योरशिलम्बमानं तं स्वस्तिमन्तं पुरुषादनीतं विहाय सामृत्युमुखात् प्रमुक्तम् गोपस्य गोपा किल नन्दमुख्या लब्धा पुनः प्रापुरदीवमोदम् अहो पदात्यद्भुतमेष रक्षसा बालो निर्वृत्तिं गमितोऽव्यगात् पुनः हिंसा स्वपापेन विहिंसिता खलसाधु समत्वेन भयाद् विमुच्यते किं नस्तपस्येण पूर्तेष्टदत्तमुद्भूतशौहृदम् यत्सम्परेत्ता पुनरेव बालको दिष्टा स्वबन्धून् प्रणयन्नुपस्थिता दृष्ट्वाद्भुतानि बहुशो नन्दगोपो बृहद्वने वसुदेव वचो भूयो मानयामास विस्मिता एकदार्भकमादाय स्वाङ्कमारोप्य भामिनी प्रस्तुतं पाययामास स्तनं स्नेहपरिप्लुताः पीतप्रायस्य जननी सा तस्य रुचिरस्मितं मुखं लालयति राजन् जृम्भतो ददृशेदम् कं रोदसी ज्योतिरनीकमासा सुरेन्द्रवाणी श्वसनाम्बुधिश्च दीपाननगांस्तदुहितवनानि भूतानि यानि स्थिरजङ्गमानि सा वीक्ष्य विश्वं सहसा राजन् स्वजान्तवेपतु सम्मील्यमृगसावाक्षी नेत्रे आसीत् सुविस्मिता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे तृणावर्तमोक्षो नाम सप्तमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ अष्टमोऽध्यायः। श्रीशुक उवाच
गर्गा पुरोहितो राजन् यदूनां सुमहातपा आनर्षा धोक्षजदिया प्रणिपाता पुरःसरं सुपविष्टं कृतातिथ्यं गिरासु नृतया मुनिं नन्दित्वा ब्रवीत ब्रह्मन् पूर्णस्य करवाम किम् माधविचलनं नृणां गृहीणां दीनचेतसां निःश्रेयसाय भगवन् कल्पते नान्यथा क्वचित् ज्योतिषामयनं साक्षात् यतच ज्ञानम् अतीन्द्रियं प्रणीतं भवता येनं पुमान् वेदपरावरम् त्वं हि ब्रह्मविदां श्रेष्ठा संस्कारान् कर्तुमर्हसि बालयोर्नयो नृणां जन्मना ब्रह्मणो गुरुः गर्गुवाच यदूनामहम् आचार्याख्यातस्य भुवि सर्वथा सुतं मया संस्कृतं ते मन्यते देवकी सुतं कंसापापमते सख्यं तव चानकदुन्दुभे देवक्याष्टमो गर्भो न स्त्री भवितुमर्हति इति संचिन्त्यन् यच्छ्रुत्वा देवक्या दारिका वचा अपि हन्ता गाक्ता शङ्कस्तर्हि तन्नो अनयो भवेत् नन्दुवाच अलक्षितोऽस्मिन् रहसि मामकैरपि गोव्रजे कुरु द्विजातिसंस्कारं स्वस्ति वाचनपूर्वकं श्रीशुकुवाच एवं सम्प्रार्थितो विप्राः स्वचीकीर्षितमेव तच्चकार नामकरणं गूढो रहसि बालयो गर्गुवाच अयं हि रोहिणीपुत्रो रमयन् सुहृदयो गुणैः आख्यास्यते रामिति बलाधिक्याद् बलं विदुः यदूनां पृथग्भावाद् सङ्कर्षणमुत्सन्त्युत आसन् वर्णाश्रयो ह्यस्य ग्रहणो अनुयुगं तनु शुक्लो रक्तस्तथा पीतम् इदानीं कृष्णतां गता प्रागयं वसुदेवस्य क्वचिज्जातस्तवात्मजा वासुदेविति श्रीमान् अभिज्ञा सम्प्रचक्षते बहूनि सन्ति नामानि रूपाणि च सुतस्य ते गुणकर्माणि रूपाणि तान्यहं वेद नो जनाः एष वा श्रेयादास्यद् गोपगोकुलनन्दना अनेन सर्वदुर्गाणि यूयं मञ्जस्तरिष्यथ पुराणेन व्रजपते साधवो दस्यु पीडिता अराजके रक्ष्यमाणा जिज्ञुर्दस्यून् समेधिता या एतस्मिन् महाभागाः प्रीतिं कुर्वन्ति मानवाः नारयो अभिभवन्ते तान् विष्णुपक्षानिवासुराः तस्मानन्दात्मजोऽयं ते नारायणसमो गुणैः श्रुत्या कीर्त्यानुभावेन गोपायस्व समाहिताः इत्यात्मानं समादिश्य गर्गे च स्वगृहं गते नन्दा प्रमुदितो मेने आत्मानं पूर्णमाशिषां कालेन व्रजताल्पेन गोकुले रामकेशवौ जानुभ्यां स पाणिभ्यां रिङ्गमाणो विजर्ण्युतु तावाघ्रियुग्मम् अनुस्कृत्य सरीसृपन्तो घोष प्रघोषरुचिरं व्रजकर्दमेषु तन्नादृष्टं मनसावनुसृत्य लोकं मुग्धप्रभीतवदूपयतुरन्ति मात्रोः तन्मातरौ निजसितौ गृणया श्नुवन्त्यो पङ्काङ्गरागरुचिरावुपगुह्य दोर्व्याम् दत्त्वा स्तनं प्रवितोस्म मुखं निरीक्ष्य मुग्धस्मिताल्पदशनं ययतु प्रमोदं यर्यङ्गनादर्शनीयकुमारलीलावन्तर्व्रजे तद्बला प्रगृहीतपुक्षैवत्सैरितस्तदुभावनुकृष्यमाणौ प्रेषन्तौ जितग्रहाजैरसुहृदसन्त्या द्रष्टंसि जलद्विजकण्टकेभ्यः क्रीडा परावति चलौ सुस्वितौ निषेद्धुं गृहाणि कर्तुमपि यत्र न तञ्जनन्योऽसेकादयापतुरलं मनसोऽनवस्थां कालेनाल्पेन राजर्षे रामकृष्णस्य गोकुले अघृष्टजाह्नवीपद्भिर्विहृतौ
पद्भिर्चक्रमधुररञ्जसा ततस्तु भगवान् कृष्णो वयस्यैर्व्रजबालकैः सा रामो व्रजस्त्रीणां चिक्रीडे जनयन्मुदम् कृष्णस्य गोप्यो रुचिरं वीक्ष्य कौमारचापलं शृण्वत्या किल तन्मातुरिचितिहोचु समागताः वत्सान् मुञ्चन् क्वचित् समये क्रोशसञ्जातहासास्तेयं स्वाद्वत्यथ दधीपया कल्पितैस्तेययोगैः मर्कान् भोजन विभजति सचेन्नातिभाण्डं विनत्ति द्रव्यालाभे सग्रहकुपितो यात्युपक्रोश्यतो कान् हस्ताग्राहे रचयतिं विधिं पीठकोलुखलाद्यच्छिद्रं ह्यन्तर्निहितवयुनासिक्यभाण्डेषु तद्वित् ध्वान्तागारे धृतमणिगणा स्वाङ्गमर्थप्रदीपं काले गोपो यैर्ग्रहकृत्येषु सुव्यग्रचित्ताः एवं धाष्ट्यान्युसति कुरुते मेहानादिनिवास्तौ स्तेयोपायविरचितकृति स्वप्रतीको यथास्ते इत्थं स्त्रीभिः सभयनयन श्रीमुखालोकिनीभिर्व्याख्यार्ता प्रहसितमुखी न ह्युपालब्धुमैक्षत एकदा क्रीड्यमानास्ते रामाद्या गोपदारकाः कृष्णो मृदं भक्षितवानिति मात्रे न्यवेदयन् सा गृहीत्वा करे कृष्णमुपालम्ब्य हितैषिणी यशोदा भयसभ्रान्तं प्रेक्षणाक्षमभासत कस्मान् वृद्धमदान्तात्मन् भवान् भक्षितवान् रहा वदन्ति तावकाहेते कुमारेऽस्ते अग्रजोऽप्ययम् श्रीकृष्णोवाच नाहं भक्षितवानयं सर्वे मिथ्यां विशंसिना यदि सत्यर्गिरस्तर्हि समक्षं पश्य मे मुखं यदेवं तर्हि व्यादेहीत्युक्ता स भगवान् नरि व्यादत्याव्याहतैश्वर्यं क्रीडामनुज बालका सा तत्र ददृशे विश्वं जगतस्त्रासुं चकं दिशा सादृदीपाब्धिभूगोलं सव्यायज्ञिन्दुतारकम् ज्योतिश्चक्रं जलं तेजो नभस्वान्वियदेव च वैकारिकाणि इन्द्रियाणि मनोमात्रा गुणास्त्रया एतद्विचित्रं सजीवकालस्वभावकर्माशयलिङ्गभेदं सूनुस्तनौ वीक्ष्य विदारितास्य व्रजं सहात्मानमवापसाङ्काम् किं स्वप्नएतदुत देवमाया किं वा मदीयो बत बुद्धिमोहा अतो अमुष्यैव ममार्वकस्य या कश्चनोत्पत्तिक आत्मयोगा अथो यथावन्नवितर्कगोचरं चेतो मनः कर्म वचोभिरञ्जसा यदाश्रयं येन यतः प्रतीयते सुदुर्विभाव्यं प्रणतास्मि तत्पदम् अहं ममासौ पतिरेक मे सुतो ब्रजेश्वरस्याखिल वित्तपासति गोपस्य गोपासा गोधनास्मे यन्मायेत्यं कुमति समे गति इत्थं विदित्तत्वायां गोपिकायां च ईश्वरा वैष्णवीं व्यतनो मायां पुत्रस्नेहमयीं विभो सद्यो नष्टस्मृतिर्गोपी सारोप्यारोहमात्मजं प्रवृद्धिस्नेहकलिलहृदयासीद यथा पुरा त्रय्या चोपनिषद्भिश्च साङ्ख्ययोगैश्च सात्वतैः उपगीयमानमाहात्म्यं हरिं सामन्यतात्मजं राजोवाच नन्दः किं करोद ब्रह्मन् श्रेय एवं महोदयम् यशोदा च महाभागा पपौ यस्यास्तनं हरि पितरौ नान्यविन्देतां कृष्णोदारार्केहितं गायन्त्यद्यापि कवयो यल्लोकसमलापहम्
श्रीशुकुवाच द्रोणो वसूनां प्रवरोधरया सभार्यया करिष्यमाणया देशान् ब्रह्मणस्तमुवाच हा जातयोर्महादेव भुवि विश्वेश्वरे हरौ भक्ति स्यात् परमालोके ययाञ्जो दुर्गतिं तरेत् अस्ति युक्ता स भगवान् व्रजे द्रोणो महायशाः यज्ञे नन्द इति ख्यातो यशोदासाधराभवत् ततो भक्तिर्भगवती पुत्री भूते जनार्दने दम्पत्यो नितरामासीद् गोपगोपीषु भारत कृष्णो ब्राह्मणयादेशं सत्यं कर्तुं व्रजे विभो सा रामो वसंचक्रे तेषां प्रीतिं स्वलीलया इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे विश्वरूपदर्शने अष्टमोऽध्यायः। वृंदावन बिहारी लाल जी की जय। अथ नवमोऽध्यायः। श्रीशुकुवाच एकदा गृहदासीषु यशोदानन्दगेहिनी कर्मान्तर नियुक्तासु निर्ममन्थ स्वयं दधि यानि यानि गीतानि तद्बालचरितानि च दधिर्निर्मन्थने काले स्मरन्ति तान्यगायत क्षौमं वासा पृथुकटितटे बिभ्रति सूत्रनन्दं पुत्रस्नेहस्नुतकुचयुगं जातकम्पं च शुभ्रो रज्ज्वाकर्षश्रमं भुज चलत्कङ्कणौ कुण्डले च सुन्नं वक्त्रं कवरविगलन्मालति निर्ममन्थ तां स्तन्यकामासाद्मन्थन्ति जननीं हरि गृहीत्वा दधिमथनानं न्यसेदत प्रीतिमावहन् तमङ्कमारूढम् अपायत स्तनं स्नेहस्नुतं सस्मितमीक्षति मुखम् अतृप्तमुत्सृज्य जवेन सायया वित्सिच्यमाने पयसि त्वधिश्रिते सञ्जातकोपाय स्फुरितारुणाधरं सन्ध्यस्य दद्भिर्दधिमन्थभाजनं भित्त्वाम्रसार्षुर्दशदस्मनारहो जघासहय्यङ्गवन्वन्तरं गता उत्तार्य गोपीषु श्रुतं पयः पुनः ब्रवीष्य सन्दृश्य तद्यमत्रकम् भग्नं विलोक्य सुसुतस्य कर्म तज्जहास तं चापि न तत्र पश्यति उलूखलाङ्ग्रे गिरोपरि व्यवस्थितम् अकार्यकामं ददतं शुचिस्थितं हयङ्गमं चौर्यविशङ्किते क्षणं निरीक्ष्य पश्चात् सुतमाङ्गमच्छनैतामाथयष्टिं प्रसवीक्ष्य सत्वर हस्ततो अरुह्यापससारभीतवत् गोप्यन्यवदामन्यमापयोगिनां क्षमं प्रवेष्टुं तपसेरितं मनः अनवञ्चमाना जननी बृहञ्चलक्ष्मणीभराक्रान्तगतिषु मध्यमा जमेन बृंसंसितकेशबन्धनश्च्युतप्रसूनानुगति परामृशत् कृतागसं तं प्ररुदन्तमक्षिणीकरसन्तमञ्जनमशणी स्वपाणिना उद्वीक्ष्यमाणं भयविवलेक्षणं हस्ते गृहीत्वा विषयन्ति वागुरत्यक्त्वा यष्टिं सुतं भीतं विज्ञायार्भकवत्सला येष किल तं बद्धुं दाम्नात्मवीर्यकोविदा नाचान्तरन् बहिर्यस्य न पूर्वं नापि चापरं पूर्वापरं बहिश्चान्तर्जगतो यो जगच्चयः तं मत्वात्मज व्यक्तं मर्तलिङ्गमधोक्षजं गोपिकोलुकले दाम्ना बबन्ध प्राकृतं यथा तददाम बधमानस्य स्वार्वकस्य कृतागसा द्वयङ्गुलोनं भूतेन सदन्देन्यच गोपिका यदासीत् तदपि नूनं तेनान्यादपि सन्दधे तदपि त्वयङ्गलं न्यूनं यद् यदा तत्बन्धनम् एवं स्वगेहधामानि यशोदा सन्ददत्यपि गोपीनां सुस्मयन्तीनां विस्मरयन्ती विस्मिता भवम् समातु शून्यगात्राया विस्रस्तकबरस्रजा
दृष्ट्वा परिश्रमं कृष्ण कृपयासीत् स्वबन्धने एवं सन्दर्शिताह्यङ्गं हरिणावृत्यवश्यता स्वावसेनापि कृष्णेन यस्येदं सेश्वरं वसे नेमं विरिञ्चो न भवो न श्रीरप्यङ्गसंश्रया प्रसादं लेभिरे गोपी यत्तत् प्राप विमुक्तिदात् नायं सुखायो भगवान् देहिनां गोपिकासुता ज्ञानिनां चात्मभूतानां यथा भक्तिं वतामि कृष्णस्तु ग्रहकृत्येषु व्यग्रायां मातरि प्रभु अद्राक्षीदर्जुनो पूर्वं गुह्यको धनतात्मजौ पुरा नारदशापेन वृक्षतां प्रापितौ मदात् नलकूबरमणिग्रीवाविति ख्यातो श्रियान्वितौ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गोपीप्रसादो नाम नवमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ दशमोऽध्यायः। राजोवाच कथ्यतां भगवेन्नेतयो शापस्य कारणं यदत् विगलितं कर्मं येन वा देवर्षिस्तमा श्रीशुकुवाच रुद्रस्यानुचरो भूत्वा सुदृप्तो धनतात्मजौ कैलासोपवने रम्ये मन्दाकिन्यां मदोत्कटौ वारुणीं मदिरां पीत्वा मदार्घूर्णितलोचनौ स्त्रीजनैरनुगायद्भिश्चेरतु पुष्पिते वने अन्तः प्रविश्य गङ्गायां भोजवनराजिनी युवतिर्भिर्गजाविव करेणुभिः यदृच्छया च देवर्षि भगवांस्तत्र कौरव अप्रसन्नारदो देवो क्षीमाणो समबुध्यत तं दृष्ट्वा व्रीडिता देव्यो विवस्वा शापसञ्चिताः वासांसि पर्यधौ शीघ्रं विवस्रौ नैव गुह्यकौ तौ दृष्ट्वा मदिरामत्तौ श्रीमदान्धौ सुरात्मजौ तयोरनुग्रहार्थाय शापं दास्यन्निदं जगौ नारदुवाच नान्यसोऽजुषतो जोष्यान् बुद्धिभ्रंशो रजो गुणा श्रीमदादाभिजात्यादिर्यत् स्त्रीद्युतमासवा हन्यन्ते पशवो यत्र निर्दयैरजितात्मभिः मन्यमानैरिमं देहं जरामृत्युनश्वरं देवसंज्ञितमप्यन्ते क्रमविडं भस्मसंज्ञितं भूतदृक् तत्कृते स्वार्थं किं वेद निरयो यथा देहा किमन्नदातुं संनिषेक्तुर्मातुरेव च मातुः पितृवार्बलिना क्रेतुरग्ने सुनोऽपि वा एवं साधारणं देहं व्यक्तं प्रभवाप्यहम् को विद्वानात्मसात् कृत्वा हन्तिं जन्तूनृते सता असता श्रीमदान्धस्य दारिद्र्यं परमञ्जनम् आत्मपन्नेन भूतानि दरिद्राः परमीक्षिते यथा कण्टकविदाग्नो जन्तूनेक्षति तां व्यथां जीवसाम्यं गतो लिङ्गेन तथा विद्धकण्टका दरिद्रो निरहस्तम्भो मुक्ता सर्वमदैरिः कृक्षं यदक्षयाप्नोति तद्धिं तस्य परन्तपः नित्यं क्षुत्क्षामदेहस्य दरिद्रस्यानकाङ्क्षिणः इन्द्रियाणि अनुशुष्यन्ति हिंसापि विनिवर्तते दरिद्रस्यैव युज्यन्ते साधवा संदर्शिना सद्भिक्षिणोति तं वर्षं तत् आराध्य विशुध्यति साधूनां संचित्तानां मुकुन्दचरणैषिणाम् उपेक्षै किं दन्तस्तम्भैरसद्भिरसदाश्रयैः तदहं मत्तयोरमाद्वा वारुण्या श्रीमदान्धयोत्तमो महदं हरिष्यामि शृणयोरेचितात्मनो
यदि महु लोकपालस्य पुत्रौ भूत्वा तमप्लुतौ न विवास समात्मानं विजानीता सुदुर्मदौ अतो रतास्थवा वर्तां स्यातां नैवं यथा पुनः स्मृति स्यान्मत्प्रसादेन तत्रापि मदनुग्रहात् वासुदेवस्य सान्निध्यं लब्ध्वा दिव्यसरक्षते वृत्तेश्वरलोकता भूयो लब्धभक्ति भविष्यता। श्रीशुकुवाच एवमुक्ता सदेवर्षिर्गतो नारायणयाश्रमं नलकूबरमणिग्रीवावासतुल्यं मलार्जुनौ ऋषेर्भागवतमुख्यस्य सत्यं कर्तुं वचो हरि जगाम शनकैस्तत्र यत्रास्त्यामयमलार्जुनौ देवर्षि मे प्रियतमो यदि मौधनात्मजौ तथा साधयिष्यामि यद्गीतं तन्महात्मना इत्यन्तरेणार्जुनयो कृष्णस्तु यमयोर्ययौ आत्मनिर्वेशमात्रेण तिर्यगतमुलूखलं बालेन निर्कसयतानुङ्गुलूखलं तदता दामोदरेण तरसोत्कलिताङ्घ्रिबन्धौ निष्पेततो परविक्रमितातिवेपस्कन्धप्रवालविटपौ कृतचण्डशब्दौ तत्र स्त्रिया परमया ककुभा स्फुरन्तौ सिद्धावुपेतकुजयोरिव जातवेदाग्रसनं प्रणम शिरसाखिललोकनाथं बद्धाञ्जलिविरजसा विदमुचतु स्म कृष्ण कृष्ण महायोगिस्त्वं माद्या पुरुषा परा व्यक्त्या व्यक्तमिदं विश्वं रूपं ते ब्राह्मणा विदुः त्वमेका सर्वभूतानां देहास्त्वात्मेन्द्रियेश्वरा त्वमेव कालो भगवान् विष्णुरव्यय ईश्वरा त्वं महान् प्रकृतिसूक्ष्मा रजः सत्त्वतमो मयि त्वमेव पुरुषोऽध्यक्षा सर्वक्षेत्रविकारवित् गृहीमाणस्तमग्राहो विकारैः प्राकृतिर्गुणैः को निवारति विज्ञातुं प्रागसिद्धं गुणसंहृतः तस्मै तुभ्यं भगवते वासुदेवाय वेदसे आत्म्योद्योतगुणसन्महिम्ने ब्रह्मणे नमः यस्यावतारा ज्ञायन्ते शरीरेष्वशरीरिणः तैस्तर्यतुल्यातिशैर्वीर्यैर्देहि स्वसङ्गतैः सा भवान् सर्वलोकस्य भवाय विभवाय च अवतीर्णोऽसभागेन साम्प्रतं पतिराशिषां नमः परमकल्याण नमः परममङ्गल वासुदेवाय शान्ताय यदूनामपतये नमः अनुजानीह नो भूमंस्तमानुचरकिङ्करौ दर्शनं नो भगवतीर्षेर्षादीरनुग्रहात् वाणी गुणानुकथने श्रवणौ कथायामस्तौ च कर्मसु मनस्तव पादयोर्न स्मृत्या शिरस्तव निवास जगत्प्रणामे दृष्टि सता दर्शनेऽस्तु भवत्तनूनां श्रीशुकुवाच इत्थं सखी सङ्कीर्तितस्ताभ्यां भगवान् गोकुलेश्वरा दाम्ना चोलुखले बद्धा प्रसन्नाः गुह्यकौ श्रीभगवानुवाच ज्ञातं मम पुरैवैतद्विष्णुः करुणात्मना यच्छ्रीमदान्धयोर्वाग्भिर्विमृंसोऽनुग्रहः कृतः साधूनां समचित्तानां सुतरां मत्कृतात्मनां दर्शनान्नो भवेद् बन्धा पुंसो क्षुणो सवितुर्यथा तद्गच्छतं मत्परमो नलकूबरसाधनं सञ्जातो मयि भावो वामीप्सिता परमो भवः श्रीशुकुवाच इति युक्तौ तौ परिक्रम्य प्रणम्य च पुनः पुनः बद्धोलूखलमामन्त्र जगमतुर्दिशमुत्तराम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे नारदशापो नाम 10मोऽध्यायः। बोली वृंदावन बिहारी लाल जी की जय। एकादशोऽध्यायः। श्रीशुकुवाच
गोपानन्दादया श्रुत्वा द्रुमयोः पततो रमं तत्रा जग्मु कुरुश्रेष्ठे निर्घात भयशङ्किताः भूम्यां निपतितौ तत्र ददर्सूर्यमलार्जुनौ बभ्रमुस्तद्विज्ञाय लक्ष्यं पतनकारणम् उलूखलं विगर्सन्तं दाम्ना बन्धं च बालकं कस्येदं कुताश्चर्यम् उत्पातिति कातराः बालावचूर्णेनेति तिर्यगतम् उलूखलम् विकर्षता मध्यगेन पुरुषाः अप्यचक्षमयि न ते तदुक्तं जगृहुर्न घटेतेति तस्य तत्बालस्योत्पाटनं तर्वो केचित् सन्दिग्धचेतसा उलूखलं विकर्षन्तं दाम्ना बन्धं समात्मजम् विलोक्य नन्दा प्रहसवदनो विमुमोचः गोपीभिः स्तोभितोऽनृत्यत भगवान् बालवत् क्वचित् उद्गायति क्वचिन्मुग्ध तद्वशो दारुयन्त्रवत् बिभर्तिर्कच्चिदागप्ता पीठकोनमानपादुकं बाहुक्षेपं च कुरुते स्वानां चाप्रीतिमाह्वन् दर्शयंस्तविदां लोकात्मनो भृत्यवस्यतां व्रजस्योवाह वैहर्षं भगवान् बालचेष्टितैः क्रीडीह भोः फलानि ते श्रुत्वा सत्तरमच्युतः फलार्थी धान्यमादाय ययौ सर्वफलप्रदः फलविक्रयणी तस्य चुध्यानं करद्वयं फलैर्पूरयद्रत्नैः फलभाण्डं पूरि च सर्वितीर्गतं कृष्णं भग्नार्जुनमथाह्वयत् रामं चारोहिणी देवी क्रीडन्तं बालकरिवृषं नोपेयातां यदाहूतो क्रीडासङ्गेन पुत्रकौ यशोदां प्रेषयामास रोहिणी पुत्रवत्सलां क्रीडन्तं सासुतं बालरतिवेलं सहाग्रजं यशोदा जोहवीत कृष्णं स्पुत्रस्नेहस्नुतस्तनी कृष्ण कृष्णारविन्दाक्ष ताते स्तनं पिब अलं विहारैच्छुच्छान्तं क्रीडाक्रान्तोऽसि पुत्रक रे रामागच्छ तातासु सानुजः कुलनन्दना प्रातरेव कृताहारास्तद्भवान् भोक्तुमर्हति प्रतीक्षते त्वां दारसाहे भोक्ष्यमाणो व्रजाधिपा एहि यावयोत्प्रियं देहि सुगृहान् यत् बालकाः धूलिधूसरिताङ्गस्त्वं पुत्रमज्जनमावह जन्मरक्षमद्य भवतो विप्रेहो देहि गांसुषि पश्य पश्य वयंस्यास्ते मातृदृष्टान् स्वलङ्कृतान् त्वं च स्नातं कृताहारो विहरस्व स्वलङ्कृता इत्थं यशोदा तं शेषशेखरं मत्वा सुतं स्नेहनिबन्धधीर्नृपा हस्ते गृहीत्वा सा राममच्युतं नीत्वा सवाटं कृतवत् यथोदयं गोपवृद्धा महोत्पाता अनुहूयवद्बृहद्वने नन्दादयः समागम्य व्रजकार्यम् अमन्त्रयन् तत्रोपनन्दननामः गोपो ज्ञानवयोधिका देशकालार्थतत्त्वज्ञः प्रियकृतरामकृष्णयोः उत्थाथ व्यमितोऽस्माभिर्गोकुलस्य हितैषिभिः आयान्त्यत्र महोत्पाता बालानां नाशहेतवा मुक्तः कथञ्चित् राक्षस्या बालज्ञा बालको ह्यसौ हरेरे अनुग्रहान्नूनं मनश्चोपरि नापतत् चक्रवातेन नीतोऽयं दैत्येन विपदं वियत् शिलायां पतितस्त्रस्त्र परित्रातः सुरेश्वरैः जन्म्रियेत द्रुमयोरन्तरं प्राप्य बालका असामान्यतमो वापि तद्यप्यच्युतरक्षणं यावदुत्पातिको हरिष्टो व्रजं नाभिभवेदिता तावद् बालानुपादाय यास्यामोऽन्यत्र शानुगाः वनं वृन्दावनं नामोपसव्यं नावकाननं गोपगोपी गवां सेव्यं पुण्याद्रितृणविरुधं
तत्रादैव यास्याम सकटान् युङ्क्तमाचिरं गोधनान्यग्रतो यात्तु भवतां यदि रोचते तच्छ्रुत्वैकधियो गोपा साधु साध्वितिवादिना व्रजान् स्वान् स्वान् समायुज्य ययुरूढपरीक्षदा वृद्धान् बालान् श्रियो राजन् सर्वोपकरणानि च अनस्वारोप्य गोपालायत्या आत्सरासना गोधनानि पुरस्कृत्य शृङ्गाण्यापूर्य सर्वथा तूर्यघोषेण माता ययुः स पुरोहिता गोप्यो रूढरथा नूतनकुचकुङ्कुमकान्तया कृष्णलीला जगुप्रीता निष्कण्ठ्य सुवाससा तदा यशोदारोहिण्यावेकं सकटमास्थिते रेजतु कृष्णरामाभ्यां तत्कथाश्रवणोत्सुके वृन्दावनं सप्रविश्य सर्वकालसुखावहं तत्र चक्रुर्व्रजावासं सकटैर्नरचन्द्रवत् वृन्दावनं गोवर्धनं यमुनापुलिना निशा वीक्ष्यासीदुत्तमा प्रीति राममाधवयोर्नृप एवं व्रजौकसां प्रीतिं यक्षन्तौ बालचेष्टितैः कलवाक्यै स्वकालेन वत्सपालौ बभूवतु अविदूरे व्रजभुवासा गोपालधारकैः चारयामास दुर्वत्सान् नानाक्रीडापरीक्षितौ क्वचिद् वादयतो वेणुं क्षेपणैः क्षिपता क्वचित् पादय किङ्कणीभिः क्वचित् कृत्रिमगोवृषैः व्रसायमानौ नरदन्तो युधाते परस्परम् अनुकृत्य ऋतैर्जन्तुश्चेरतु प्राकृतौ यथा कदाचित् यमुनातीरे वत्सान् सारयतो स्वकैः वयस्यै कृष्णबलयोर्जिघांसुदैर्तयागमत्तं वत्सरूपिणं वीक्ष्य वत्सयूथगतं वरिदर्शयन् बलदेवाय सनरमुग्धैवासदत् गृहीत्वा परपादाभ्यां शालाङ्गूलमच्युता भ्रामयित्वा कपिथाग्रे प्राहिणोदगतजीवितं सा कपिथैर्महाकाया पात्यमानैः पपातः तं वीक्ष्य विस्मिता बाला संसत्सु साधु साध्विति देवाश्च परिसन्तुष्टा बभूव पुष्पवर्षिणा तौ वत्सपालकौ भूत्वा सर्वलोकैकपालकौ सप्रातरासौ गोवत्सान् सारयन्तो विचेरतु स्वं संवत्सकुलं सर्वे पाययिष्यन्ति एकदा गत्वा जलयाशयाभ्यासं पाययित्वा पपुर्जलं ते तत्र ददर्शु बाला महासत्त्वमवस्थितं तत्र सुरवर्षनिर्भिन्नं गिरेः शृङ्गमिवच्युत सा वै बको नाम महानसुरो बकरूपधृक् आगत्य सा कृष्णं तीक्ष्णतुण्डोऽग्रसद्बली कृष्णं महाभगग्रस्तं दृष्ट्वा रामदयोर्भका बभूरिन्द्रियाणीव विना प्राणं विचेतसा तं तालमूलं प्रदहन्तमग्निवद् गोपालसूनं पितरं जगद्गुरो चक्षर्दसत्योऽतिरुक्षाक्षतं बकस्तुण्डेन हन्तुं पुनरभ्यपद्यत् तमापतन्तं सनिगृह्य तुण्डयोर्दोभ्यां बकं कंससखं सतां पति पश्यत्सु बालेषु ददारे लीलया मुदा वहो वीरणवददिवौकशां तदा वकारिं सुरलोकवासिना समाकिरन्नन्दनमल्लिकाद्भिः समीडिरेचान् संस्तवैस्तद्वीक्ष्य गोपालसुता विशिस्मिरे मुक्तं कांस्यादुपलभ्य बालका रामादया प्राणमिवेन्द्रियो गणा स्थानागतं तं परिरभ्य निर्विता वृणीय वत्सान् व्रजमेत तज्जगो श्रुत्वा तद्विस्मिता गोपा गोपश्चाति प्रियादृता प्रेत्यागतमिहोत्सुक्यादैक्षन्त त्रसिते क्षणा अहो बतास्य बालस्य बहवो मृत्योभवन्
अप्यासीद् विप्रियं तेषां कृतं पूर्वं यतो भयम् अथाप्यभिभवन्तेनं नैवं ते घोरदर्शना जिह्वाशयैनमासाद्य नश्यन्त्यग्रो पतङ्गवत् अहो ब्रह्मविदां वाचो नासत्या सन्तकर्षिते गर्भो यदाह गर्गो यदाह भगवान्नन्वभावि तथैव तत् इति नन्दादयो गोपा कृष्णरामकथां मुदा कुर्वन्तो रममाणास्य नाविन्दन् भववेदनाम् एवं विहारै कौमारं जहतु व्रजे नीलायने सेतुबन्धैर्मकटोत्प्लवनानि दिवि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे भगवद्गीता नाम एकादशोऽध्याय। बोले वृंदावन बिहारी लाल जी की जय। अथ द्वादशोऽध्याय। श्रीशुकवाच क्वचिद्वनासाय मनोदधद्व्रजात् प्रातः समुत्थाय वयस्य वत्सपान् प्रबोधयच्छृङ्गरवेण चारुणा विनिर्गितो वत्सपुरःसरो हरिः तेनैव साकं व्रतुका सहस्रशा स्निग्धा सुशृङ्गवेत्रविषाणये तवा स्वान् सहस्रोपरिसङ्ख्यान्वितान् वत्सान् पुरस्कृत्य विनिर्ययुर्मुदा कृष्णवत्सरसङ्ख्यातरयूथीकृत्य सवत्सकान् चारयन्तोर्भलीलाभिर्विजृहुस्तत्र तत्रः फलप्रवालस्तवकसुमनापीक्ष्यधातुभिः काञ्चीगुञ्जामणिस्वर्णभूषिताप्यभूषयन् मुष्णन्तोऽन्योन्यसिक्यादीन् ज्ञातानाराञ्च चिक्षुको तत्रत्याश पुनर्दूरात् सन्तस्य पुनर्ददो यदि दूरं गतः कृष्णो वनसोऽवेक्षणायतम् अहं पूर्वम् इति संस्पृशरेमिरे केचिद् वेणून् वादयन्तो ध्यां ताशृङ्गाणि केचिद् भृङ्गैर्भ्रगायन्ता कूजन्ता कोकिलैः परे भिक्षायाभिप्रधावन्तो गच्छन्ता साधुहंसकैः बकैरुपविशन्तस्य नृत्यस्य कलाभिः विकर्षन्तं कीशबालानारोहन्तस्य दैत्यैर्द्रुमान् विकुर्वन्तस्य तैः साकं प्लवन्तस्य पलाशिषु शयाकम्भेकैर्विलङ्घन्तं सरितप्रश्वसम्प्लुताः वियसन्तः प्रतीक्षायाः सन्तस्य प्रतिस्वनान् इत्थं सतां ब्रह्मसुखानुभूत्या दास्यं गतानां परदैवतेन मायाश्रितानां नरदारकेण साकं विजहनुं कृतपुण्यपुञ्जा यत्पादपांसुरबहुजन्मकृक्षतो धृतात्मवीर्योगिभिरप्यलभ्या स एवं यदृग्विषया स्वयं स्थिता किं वर्ण्यते दिष्टमतो व्रजौकसाम् अथागनामाव्यपतन्महासुरंस तेषां सुखक्रीडनवीक्षणाक्षमा नित्यं यदन्तर्निजजीवते सुभिपीतामृतैरप्यमरैः प्रतीक्षते दृष्ट्वार्भकान् कृष्णमुखान् नगासुरा कंसानुशिष्टा सबकीबकानुजा अयं तु मे सोदरनासिकृतयोर्दयोरमयमैनं सबलं हनिष्ये एते यदा मद्सुहृदोऽस्तिलापा कृतास्तदा नष्टसमाव्रजौकसा प्राणे गते वर्षमशुकानुचिन्ता प्रजा शवा प्राणभृतो हि एते
इति व्यवस्या जगनं बृहद्वपुषयोजनायां महाद्रिविपीवनं धृत्वाद्भुतं व्यातगुहाननं तदा पथिव्यसेतृगसनाशया खला धराधरोष्टो जलदोत्तरोष्टो धराधरयाननान्तो गिरिशृङ्गद्रष्टा ध्वान्तान्तरास्यो वितताङ्ग जिह्वा परुषानिलश्वासदवेक्षिणोष्णः दृष्ट्वां तं तादृशं सर्वे मत्वा वृन्दावनश्रियं व्याता जगरतुण्डेन हतप्रेक्षन्ते स्म लीलया अहो मित्राणि गततसत्त्वकूटं पुरस्थितम् अस्मत्सङ्ग्रसन्व्यात्तव्यालतुण्डायते न वा सत्यं सत्यमर्ककारारक्तमुत्तराहनुवद्घनम् अधराहनुवद्रोधस्तत्प्रतीक्षायारुणं प्रतिस्पर्धेते सृकिभ्यां सव्यासव्येन गोदरे तुङ्गसृङ्गालयोपेत्यादंष्ट्राभिश्च पश्यत आश्रितायां मार्गोऽयं रसना प्रतिगर्जति येषामन्तर्गतं ध्वान्तम् एतदभ्यन्तराननं दावोष्णकरवातोऽयं श्वासवद्भाति पश्यत तदग्धसत्त्वदुर्गन्धोऽप्यन्तरामि सुगन्धवत् अस्मान् किमत्र ग्रसितानि मिष्टान्नयं तथा चेद् भगवद्विनक्ष्यति क्षणादनेनेति वकार्युसन्मुखं वीक्षोदृशन्ताः करताडनर्ययो इत्थं मितो तथ्यमतञ्जगभासितं श्रुत्वा विचिन्तेत्य वृषामृषायते रक्षो विदित्वाखिलभूतरक्षिता स्वानां निरोद्धुं भगवान् मनो ददे तावत् प्रविष्टास्म तु सुरोदरान्तरं परं न गीर्णासि सवासवत्सा प्रतीक्षमाणेन वकारिवेशनं हतस्वकान्ता स्मरणेन रक्षसा तान् वीक्ष्य कृष्णा सकलाभयप्रदो ह्यनन्यनाथान् स्वकरादवच्युतान् दीनाश्च मृत्योर्जठराग्निघासान् प्रणार्दितोद्दिष्टकृतेन विस्मिता कृत्यं किमत्रास्य खलस्य जीवनं नवामि सा च सतां विहिंसनम् द्वयं कथं स्यादिति संविचिन्ता ज्ञात्वा विसन्तुण्डमशेषगृदृग्घरी तदा गणच्छदा देवा भयादाहेति चक्रुषु जरियुषे च कंसाद्या कौणपास्त्वघबान्धवाः तच्छुत्वा भगवान् कृष्णस्त्वव्यव्यासार्ववत्सकं चूर्णिशीकीर्षोरात्मानं तरसा बभृधे गले ततोऽवतिकायस्य निरुद्धमार्गिणो ह्युद्गीर्णदृष्टे भ्रमतस्त्वितस्ततः पूर्णमन्तरङ्गे पवनो निरुद्धो मूर्धन् विनिष्पाट्य विनिर्गतो बहिः तेनैव सर्वेषु बहिर्गतेषु प्राणेषु वत्सान् स्वहृदा परे तान् दृष्ट्वा सयोत्थाप्य तदन्विता पुनर्वक्त्रान्मुकुन्दो भगवान् विनिर्ययौ पीनाहि भोगोत्थितमद्भुतं महज्योति स्वधाम्ना ज्वलयद्दिशो दश प्रतीक्षकेव स्थितमीश निर्गमं विवेश तस्मिन् मिशितां दिवौकुसां ततोऽतिहृष्टा सुकृतो कृतार्णं पुष्पैः सुराप्सरसस्य नर्तनैः गीतैः सुगावाद्यधराश्च वाद्यकैः स्तवैश्च विप्राजयनी स्वनिर्गणा तदद्भुतस्तोत्र सुवाद्यगीतिका जयादिनैकोत्सवमङ्गलस्वनान् श्रुत्वा स्वधाम्नोऽन्तरात्मना
त्यजयागतोचिराद् दृष्ट्वा महिषस्य जगाम विस्मयम् राजन्यनाजगरं चर्मशुष्कं वृन्दावने अद्भुतं व्रजौघसां बहुतितं बभूव क्रीडागह्वरम् एतत् कौमारजं कर्म हरे रामात्मा हि मोक्षणम् मृत्योपौगण्डके बाला दृष्टो चोर्विस्मिता वृजे नैतद्विचित्रं मनुजार्भमायिनः परावराणां परमस्य वेधसा अगोपि यत्स्पर्शनधौतपातका प्रपात्मसाम्यं त्वसतां सुदुर्लभम् सकृतजतङ्गप्रतिमान्तराहिता मनोमयी भागवतीं ददौ गतिं स एव नित्यात्मसुखानन्त्यभूत्यवीवयुदत्तमायोऽन्तर्गतो हि किं पुनः श्रुत्वाच इत्थं द्विजायादवदेव दत्ता श्रुत्वा स्वरातुश्चरितं विचित्रं पप्रच्छ भूयोऽपि तदेव पुण्यं वयास किं यन्निगृहीतचेताः राजोवाच ब्रह्मन् कालान्तरकृतं तत्कालीनं कथं भवेत् यत् कौमारे हरिकृतं जगूपौगण्डकेर्भका तद्ब्रूहि मे महायोगिन् परं कौतूहलं गुरो नूनं मे ददरेरेव माया भवति नान्यथा वयं धन्यतमालोके गुरोऽपि छत्रबन्धवः यत् पिबामो मुहुस्त्वत्वः पुण्यं कृष्णकथामृतं श्रुत्वाच इत्थं स्म पृष्टः वादरायणिस्तत्स्मतारितानन्तरताखिलेन्द्रिया कृच्छात् पुनर्लब्धबहिर्दृशिः शनैर्प्रत्याहतं भागवतोत्तमोत्तम इति श्रीमद्भागवते महापुराणे पारमहंस्यां सहितां दशमस्कन्धे पूर्वार्धे द्वादशोऽध्यायः बलिवृन्दावन बिहारी लाल जी की जय। अथ त्रयोदशोऽध्यायः श्रीशुकुवाच साधुपृष्टं महाभाग त्वया भागवतोत्तमं यन्नूतनयसि सस्य शृण्वन्नपि कथां मुहुः सतामयं सारभृतां निसर्गो यदर्थवाणी श्रुतिचेतसामपि प्रतिक्षणं नव्यवदच्युतस्य स्त्रियां विटानामिव साधुवार्ता शृणुष्वावहितो राजन्नपि गुह्यं वदामि ते ब्रूयुस्निग्धस्य शिष्यस्य गुरुः गुह्यमप्युत तथागवदनामृतो रक्षित्वा वत्सपालकान् सरितपुलिनमानीय भगवानिदमब्रवीत् अहोवतिरम्यं पुलिनं वयस्या स्वकेलिसम्पन्नमृदुलाक्षवालुकम् स्फुटस्तरोगन्धरतालिपत्रिध्वनिप्रतिध्वानलसद्रमाकुलम् अत्र भोक्तव्यमास्माभिर्दिव्यां रूढं सुधार्दिताः वत्सा समीपे पपीत्वा चरन्तुं शनकैस्तृणम् वत्सा समीपे पीत्वा चरन्तु शनकैस्तृणम् तथेति पाययित्वार्भा वत्सानारुध्य साद्वले मुक्त्वा सिक्यान् बुभुजु समं भगवता मुदा कृष्णस्य विश्वकपुरुराजिमण्डलैरभ्याननः फुल्लदृशो व्रजार्भकाः सहोपविष्टा विपिने विरेजुः यथाम्भोरुः कर्णिकाया केचित् पुष्पैर्दलैः केचित् पल्लवरङ्कुरैः फलैः सिग्भिस्त्वग्भिर्त्रसद्भिश्च बुभुजो कृतभाजनाः सर्वे मिथो दर्शयन्ता स्वस्य भोज्यरुचिं पृथक् हसन्तो हासयन्तश्चाभ्यवज्जहुसहेश्वराः बिभ्रद्वेणुं जठरपटयो शृङ्गवेत्रे च कक्षे वामे पाणौ मसृणकवलं तत्फलान्यङ्गुलीषु
तिष्ठन्मध्ये स्वपरिश्रुतो हासयन्नर्मभिः स्वै स्वर्गे लोके मिशति बुभुजो यज्ञभुगबालकेलिः भारतैवं वत्सपेषु भुञ्जानेष्वच्युतात्मसु वत्सास्त्वन्तर्वने दूरं विविशु तृष्णलोभिताः तान् दृष्ट्वा भयसन्त्रस्तान्नूचे कृष्णोऽस्य भीभयम् मित्राणासान्मा विरहं ते हान्यसे वत्सकानहम् इत्युक्ताद्रिदरीकुञ्च गह्वरे स्वात्मवत्सकान् विचिन्वन् भगवान् कृष्णः शापि सपाणि कबलो ययौः अम्भोजन्मजनिन्दस्तन्तर्गतो मायार्भकस्य सेतुर्द्रष्टुं मञ्जुं मयि त्वमन्यदपि तत्वत्सानितो वत्सपान् नीत्वान्यत्य कुरुद्वाहन्तर्दधातकेऽवस्थितो यः पुरा दृष्ट्वा घासुरमोक्षणं प्रभवता प्राप्तः परं विस्मयम् ततो वत्सान् दृष्ट्वैत्यपुलिनेऽपि च वत्सपान् उभावपि वने कृष्णो विचिकाय समन्तता क्वापि दृष्ट्वान्तर्विपने वत्सान् पालांस विश्ववित् सर्वं विधिकृतं कृष्णा सहसावजगामः तथा कृष्णो मुदं कर्तुं तन्मातॄणां च कस्य च भूया इदमात्मानं चक्ते विश्वकृदीश्वरा यावत् वत्सपवत्सकाल्पकवपुर्यावत् कराङ्ग्रयादिकं यावद् यष्टिविषाणवेणुदलसिग यावद् विभूषाम्बरं यावच्छीलगुणाभिधाकृतिवयो यावद् विहारादिकम् सर्वं विष्णुमयं गिरो अङ्गवदजा सर्वस्वरूपो बभौ स्वयमात्मात्मगो वत्सान् प्रतिवार्यात्मवत्सपय्य क्रीडन्नात्मविहारश्च सर्वात्मा प्राविशद्व्रजं तद्वत्सान् प्रतङ्ग्य नीत्वा ततद्गोष्ठे निवेश्य च तदात्मा भवत राजन् तत्सद्म प्रविष्टवान् तन्मातुरो वेणुरवत्वरोथिता उत्थाप्य दोर्भिः परिरभ्य निर्भरं विस्नेहस्नुततन्यपय सुदासवां मत्वा परं ब्रह्मसुधानपायन् ततो नृपोन्मर्दनमञ्जलेपनालङ्काररक्षातिलकासनादिभिः संलालिता स्वाचरितैः प्रहर्षयन् सायं गतो यामयमेन माधवा गावस्ततो गोष्ठमुपेत सत्वरम् ओङ्कारघोषैः परहूतसङ्गतान् स्वकान् वत्सतरान् पायन् मुहुर्लिहन्त्यास्नवधौतसम्पया गोपीनां मातृतास्मिन् सर्वास्नेहर्दिकाम्बिना पुरोवदास्वपि हरेस्तोक्ता माया विना प्रजौगसां स्वतोकेषु स्नेहवल्याब्धमुन्महम् सनैर्णी सीमा बभृदे यथा कृष्णे त्वत्पूर्ववत् इत्थमात्मात्मानं वत्सपालमिषेणशा पालयन् वत्सपो वर्षं चिक्रीडे वनगोष्ठयोः एकदा चारयन् वत्सान् स रामो वनमाविशत् पञ्चसासु त्रियामासु हायनापूरणीष्वशः ततो विदुराचरतो गावो वत्सानुपव्रजं गोवर्धनाद्रिशिरसि चरन्त्यो ददृस्तृणं दृष्ट्वा तत् स्नेहवशो वस्य स्मृतात्मा स गोव्रजो अत्यात्मपदुर्गमार्गादिपादककूदग्रीव उदास्य पुक्षो अगाध धूमकृतैराश्रुपया जमेन्
समेत गावोध वत्सान वत्सवज्रोप्यपायन् गिलन्तीव चाङ्गानि हिल्यन्त्यासोदसंपयः गोपस्त्रोधनायासमोऽङ्ग्यलजोर्मन्युना दुर्वादुकृतो अभ्येत गोवत्सेर्ददृशुषुतान् तदीक्षणोत् प्रेमरसाप्लुताशया जातानुरागा गतमन्योर्भकान् उदूयदोर्विपरिरभ्यमूर्धनिग्राणैर्वापु परमां मुदं ते तथा प्रवयसो गोपास्तोकाश्लेषु सुनिर्वृताः कृच्छान् शनैर्पगतास्तदनुस्मृत्योदरस्रवः ब्रजस्य रामः प्रेमेधिर्वीक्षेत्योत्कण्ठ्यमनुक्षणं मुक्तस्तनेष्वपत्येषु अपहेतुविदचिन्तयत् किमेदद्भुतं विवासुदेवे अखिलात्मनि ब्रजस्य सात्मनस्तोकेष्वपूर्वं प्रेम वर्धते केयं वा कुत आयाता दैवी वा नार्युतासुरी प्रायो मायास्तु मे भर्तुर्नान्या मेऽपि विमोहिनी इति सञ्चित्य दासार्यो वत्सान् सवसानपि सर्वानाचष्ट वैकुण्ठं चक्षुषा वयनेन सा नैते सुरेशा ऋषयो न चैते त्वमेव भासिष विदाश्रेऽपि सर्वं पृथक्तं निगमात् कथं वदेत्युनिवृत्तं प्रभुणा वलोऽवैत् तावेदात्मा भूरात्मानि नित्रुट्य नेहसा पुरोवदब्धं क्रीडन्तं ददृशे सकलं हरिं यावन्तो गोकुले बाला सवत्साः सर्व एव हि मायाशये शयाना मेनाद्यापि पुनरुत्थिताः इतेते त्रैकूत्तत्रा मन्माया मोहितेतरै तावन्तेव तत्राब्धं क्रीडन्तो विष्णुना समम् एवमेतेषु भेदेषु चिरं धीत्वा सात्मभू सत्याकेकतरेणेति ज्ञातुं नेष्टे कथञ्चन एवं सम्मोहयन् विष्णुं विमोहं विश्वमोहनं स्वयं मायाजोऽपि स्वमेव विमोहितः तं यां तमोवन्नैहारं खद्योतार्चिरिवाहनि महतीतरमायस्यं निहन्त्यात्मनि युज्यता तावत् सर्वे वत्सपाला पश्यतोजस्य तत्क्षणात् बदृश्यन्त घनश्यामा पीतकौशेयवाससा चतुर्भुजा शङ्खचक्रगदा राजीवपाणयः किरीटिनः कुण्डलिनो हारिणो वनमालिनः श्रीवत्साङ्गदोरत्नकङ्गडपाणयः नूपरैककटिर्भ्राता कटिसूत्राङ्गुलीयकैः तुलसी नवदामभिः कोमलैः सर्वगात्रेषु भूरिपुण्ड्यवदर्पितैः चन्द्रिकाविशदस्मैरेशारुणापाङ्गवीक्षितैः स्वाकार्थानि रजा सत्त्वाभ्याः सृष्टुपालकाः आत्मादिस्तम्भपर्यन्तमूर्तिमद्विश्चराचरैः नृत्यगीताद्यनेकार्यैः पृथक् अणिमाद्यैर्महिमभिर्जाद्याभिर्विभूतिभिः चतुर्विंशतिभिस्तत्त्वैपरीता महदादिभिः कालस्वभावसंस्कारकामकर्मगुणादिभिः स्वमहिद्वस्तमहिर्तमहिभिर्मूर्तिमद्भिरुपासिताः सत्यज्ञानानन्दानन्दमात्रैककरसमूर्तयः अस्पृष्ट्यभूरिमाहात्म्या अपि उपनिषदृशाम् एवं सकृत् ददर्शाजः परब्रह्मात्मनोऽखिलान्
यस्य भाषा सर्वमिदं विभाति सचराचरं ततोऽवति कोद्वृत्तस्मितैकादशेन्द्रियः तद्धाम्नाभूत जस्तूष्णीं पूर्देव्यन्तीव पुत्रिका इति रेषे अतर्के निजमहिमनि स्वप्रमितिके परत्राजातो अतन्निरसनमुखब्रह्मकमितौ अनीसेऽपि द्रष्टुं किमिदमिति वा मुह्यति सति चक्षादाजो ज्ञात्वा सपति परमोऽजाजमनिगां ततोर्वाक् प्रतिलब्धाक्षः का परेतवदुत्थिता कृक्षान् दुन्मील्य वै दृष्टिराचष्टेदं सहात्मना सपद्देवाभिता पश्यन्ति सोपश्यत् पुरस्थितं वृन्दावनं जनाजीव्यं द्रुमाकीर्णं समाप्रियं यत्र नैसर्गदुर्वैरासहासनमृगादयः मित्राणि वाजितावास दुतरुटतरसकादिकं तत्रोद्वहत् पशुपवंशसित्तुनाट्यं ब्रह्माद्वयं परमनन्तमगाधबोधं वत्सान् सखीन् पुरा परितो विचिन्वदेकं सपाणिकवलं परमेष्टचष्ट दृष्टा त्वरेण निजधोरणतोऽवतीर्य त्वां बपूकनकदण्डमिवापिपात्य स्पृष्टा चतुर्मुकुटकोटिभिरङ्घ्रियुग्मं नत्वा मुदस्रसुजलैर्कृताभिषेकम् उत्थायोत्थाय कृष्णस्य चिरस्य पादयो पतन् आस्ते महित्वं प्राग्दृष्टं स्मृत्वा पुनः पुनः शनैरथोत्थाय परिमिज्य लोचने मुकुन्दमुद्वीक्ष्य विनम्रकन्धराकृताञ्जलिर्प्रश्रयवान् समाहिता सवे पथुर्गदयैलतेलया इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे त्रयोदशोऽध्यायः वृन्दावन बिहारी लाल जी की जय। चतुर्दशोऽध्यायः ब्रह्मोवाच नौमीड्यं ते अब्रवपुषे तडिम्बराय गुञ्जावतंसपरिपीक्षलसन्मुखाय वन्यस्रजे कवलवेत्र विषाणवेणु लक्ष्मश्रिये मृदुपदे पशुपाङ्गजाय अस्यापि देववपुषो मदनुग्रहस्य स्वक्षेमामयस्य नतभूतमयस्य कोऽपि नेसेमहितवसितं मनसान्तरेण साक्षात् तवैकिमुतात्मसुखानुभूते ज्ञाने प्रयासमुदपासे नमन्त एव जीवन्ति सन्मुखरिता भवदीयवार्तां स्थाने स्थितां श्रुतिगतां तनुवाङ्मनोभिर्ये प्रायसो जितोऽप्यसितः श्रीलोक्यां श्रेयस्तुतिं भक्तिमुदस्यते विभो क्लिश्यन्ति ये केवलबोधलब्धये तेषामसौ क्लेश एव शिष्यते नान्यद् यथा तुषावघातिनां पुरेऽवो मन्वहोऽपि योगिनस्त्वदर्पितेह निजकर्मलब्धया विबुद्धभक्त्यैव कथोपि नीतया प्रपेदिरे अंजोच्युत ते गतिं परां तथापि भूमन्महिमा गुणस्य ते विबोध दुर्मर्हत्यमलान्तरात्मभिः अविक्रियात् स्वानुभवादरूपतो अनन्यबोध्यात्मतया न चान्यथा गुणात्मनः स्तेऽपि गुणान् विमातुं हितावतीर्णस्कैश्रीर्यस्य कालेन यैर्वा विमिता सुकल्पैर्भूपांसवाक्यमेका द्विभाषा तत्तेऽनुकम्पां सुसमीक्ष्यमाणौ भुज्वानेवात्मकृतं विपाकं
हृद्वाग्वपुभिर्विदधन्नमस्ते जीवेत यो मुक्तिपदे सदाय भाक् पश्येष मे नार्यमनन्तयाद्ये परात्मनि त्वय्यपि मायिमायिनि मायां वितत्ते च्युतमात्मवैभवं ह्ययं कियानेक्षिमिवार्चिरग्नौ अतः क्षमस्वाच्युत मे रजो भूयो ह्यजानतस्त्वत्पृथगीसमानिनः अजावलेपान्धतमोऽन्धचक्षुष एषोऽनुकम्प्यो मयि नाथमानिति क्वाहं तमो महदङ्कचराग्निवार्भूसंवेष्टिताण्डघटसप्तवितस्तिकायः क्वेति विधा विगणिताण्डपराणुचर्या वात्वाध्वरोमविवरस्य च ते महित्वम् उत्क्षेपणं गर्भगतस्य पादयो किं कल्पते मातुरधोक्ष जागसे किमस्ति नास्ति व्यपदेशभूषितं तवास्ति कुक्षे कियदपन्यनन्तः जगत्त्रयान्तो दधि सम्प्लवो दे नारायणस्योदरनाभिनालात् विनिर्गितो अजस्त्रीवाङ्घ्नैवामृषा किं त्वीश्वर त्वन्नत विनिर्गितोऽस्मि नारायणस्त्वं न हि सर्वदेहिनाम् आत्मा सधीशाखिललोकसाक्षी नारायणो मङ्गमनरभूजलायनात् तच्चापि सत्यं न तवैव माया तच्चेज्जलस्थं तव सजग्द्वपु किं मे न दृष्टुं भवगवंस्तदैव किं वा सुदृष्टं हृदि मे तदैव किं नो सपद्येव पुनर्व्यदर्शि अत्रैव मायाधमनावतारे ह्यस्य प्रपञ्चस्य बहिस्फुटस्य कृतस्नशान्तर्जठरे जनन्या माया त्वमेव प्रकटीकृतं ते यस्य कुक्षाविदं सर्वं सात्मं भाति यथा तथा त्वय्यपीह तत्सर्वं किमिदं मायया विना अद्यैव त्वदृते यस्य किं न ते माया त्वमादर्शित मे कोऽसि प्रथमं ततो व्रजसुहृद वत्सा समस्तापितावन्तोऽसि चतुर्भुजास्तदखिलैः साकं मयोपासितास्तावन्तेव जगन्त्यभूस्तदमितं ब्रह्माद्वयं शिष्यते अजानतां त्वत्पदवीमनात्मनात्मनात्मानं भासि वितत्य मायां सृष्ट्वा विवाहं जगतो विधानस्तिव त्वमेषोऽन्त इव नेत्रः सुरेश्वशीश्व तथैव निःस्वपि तिर्यक्षुयादस्वपि ते जनस्य जन्मासतां दुर्मदनिग्रहाय प्रभो विधाता सदनुग्रहाय च को वेति भूमन् भगवन् परात्मन् योगेश्वरोऽतिर्भवतस्त्रिलोक्यां क्व वा कथं वा कति वा कदेति विस्तारयन् क्रीडसि योगमायां तस्मादिदं जगदशेषमत्सत्त्वस्वरूपं स्वप्नाभमस्तधिषणं पुरुदुःखदुःखं त्वय्यैव निकषोकबोधतनावनन्ते मायाद उद्यदपि यत् स दिवावभाति एकत्स्वमात्मा पुरुषः पुराणः सत्यः स्वयं ज्योतिरनन्तयाद्यः नित्योऽक्षरो अज्रसुखो निरञ्जनः पूर्णद्वयो मुक्त उपाधितोऽमृतः एवं विधो त्वां सकलात्मनामपि
स्वात्मानमात्मात्मतया विचक्षते गुरुवर्कलब्धोपनिषत्सु चक्षुषा ये ते तरन्तीव भनानृतां बुधिम् आत्मानैवात्मतया विजानतां तेनैव जातं निखिलं प्रपञ्चितं ज्ञानेन भूयोऽपि च तत्प्रलीयते रज्ज्वामहेर्भोगभवाभवौ यथा अज्ञानसंज्ञौ भवबन्धमोक्षौ द्वौ नाम नान्यौ सतरितज्ञभावात् अजस्र चिन्त्यात्मनि केवले परे विचार्यमाणे तरणाविवाहनि तमात्मनं परं मत्वा परमात्मानमेव चात्मा पुनर्बहिर्मृग्ये अहो अज्ञजनताज्ञता अन्तर्भवे जनन्तभवनन्तमेवं ह्यन्तत्यजन्तो मृगयन्ति सन्तः असन्तमप्यन्तम्यन्तरेण सन्तं गुणं तं किमुयन्ति सन्तः अथापि ते देवपदाम्बुजद्वयप्रसादलेशानुगृहीत एव हि जानाति तत्त्वं भगवन्महिम्नो न चान्यो कोऽपि चिरं विचिन्वन् तदस्तु मे नाथ स भूरिभागो भवेद्वान्यत्र तु वातिरश्याम् एनाहमेकोऽपि भवज्जनानां भूत्वा निसेवे तव पादपल्लवम् अहोति धन्या व्रजघोरमणयास्नानव्रतं पीतमतीव ते पुनः यासां विभो वत्सत्रात्मजात्मना यत्तृप्तयेद्यापि न चालमध्वरा अहो भाग्यं नन्दगोपव्रजौकसां जनमिन्द्रं परमानन्दं पूर्णं ब्रह्म सनातनम् येषां तु भाग्यमहिमाच्युततावदास्तामेकादशैः वयं बत भूरिभागा एतदृशीकचषकैरसकृत पिबामः सर्वादयोङ्घ्रयुधजमध्वमृतासवं ते तद्भूरिभाग्यमिह जन्म किमप्यटव्यां यद्गोकुलेऽपि कतमाङ्घ्रिरजोऽभिषेकम् यज्जीवितं तु निखिलं भगवान् मुकुन्दस्त्वद्यापि यत्पदरजा श्रुतिमृग्यमेव येषां घोषनिवासिनामुत भवान् किं देवरातेति नश्चेतो विस्फलात् फलं तदपरं कुत्राप्येन मुह्यति सद्वेषादिव पूतनापि सकुला त्वामेव देवा पिता यद्धामार्थसुहृत्प्रियात्मा तनयप्राणाशयास्त्वत्कृते तावद्रागादयास्तेनास्तावद् कारागृहं गृहं तावन्मोहो गृह्णिगडो यावत् कृष्णानते जनाः प्रपञ्चोऽपि विडम्बयसि भूतले प्रपन्नजनतानन्दसन्दोहं प्रतितुं प्रभो जानन्तेव जानन्तु किं बहुक्त्या न मे प्रभो मनुष्यो वपुषो वाचो वैभवं तव गोचरा अनुजानीह मा कृष्ण सर्वं तं वेत्सि सर्वदृक् त्वमेव जगतामनाथं जगदेतत्त्वार्पितम् श्रीकृष्ण वृष्णिकुलपुष्करसजोषदायिन् स्मानिर्जरद्विज पशुदधिर्वृद्धिकारिन् उद्धर्मसार्वहर्षितिराक्षसदुर्गाकल्मार्कमर्यन् भगवन् नमस्ते श्रीशुकुवाच इत्यविष्टूय भूमानं त्रिपरिक्रम्यपादयोः नत्वाभीष्टं जगद्धाता स्वधाम प्रत्यपद्यत ततोऽनुज्ञाप्य भगवान् स्वयंभुवं प्रागवस्थितान् वत्सान् पुलिमानिन्ये यथा पूर्वसखं स्वकम्
एकस्मिन्नपि यातेऽब्धे प्राणे समजान्तरात्मनः कृणमायाहता राजन् क्षणार्धं मे निरेर्वकाः किं किं न विस्मरन्ति मायामोहितचेतसः यन्मोहितं जगत् सर्वं भीक्ष्णं विस्मृतात्मकम् ऊचुक्षुहृदं कृष्णं स्वागतं ते तिर्हसा नैकोऽभ्यजो नैक्योऽभ्यभोजिकवल एहिता साधु भुज्यताम् ततो हसन् ऋषिकेशोऽभ्यवैरितसदार्भकैः दर्शयन्स चरमा जगरं न्यवर्तत वनाद्व्रजम् वर्यप्रसूननवधातु विचित्राङ्गा प्रोद्दाम वेणुदल शृङ्गरवोत्सवाढ्या वत्सानगणन्नु गगीतपवित्रकीर्तिर्गोर्पितृगुत्सवदृशि प्रविशेषगोष्ठम् अद्यानेन महाव्यालो यशोदानन्दसूनुना हतो वैता वयं चास्मादिति बाला व्रजे जगुः राजोवाच ब्रह्मन् परोद्भवे कृष्णे यान् प्रेमा कथं भवेत् यो भूतपूर्वस्तोकेषु सोद्भवेद्वसि कथ्यतां श्रीशुकुवाच सर्वेषामपि भूतानां नृपस्वात्मैव वल्लभा इतरे अपत्यवित्ताद्यास्तद्वल्लभ्यतयैव हि तद्राजेन्द्र यथा स्नेहः स्वस्वकात्मनि देहिनां न तथा ममतालं विपुत्रवित्तगृहादिषु देहात्मवादिनां पुंसामपि राजन्यसत्तमा यथा देहः प्रियतमस्तथा न्यहनूये च तं देहोऽपि ममताभागचेत् हर्षो नात्मवत्प्रियः यज्जीर्यद् देहस्मिन् जीवितासा बलीयसी तस्मात् प्रियतमः स्वात्मा सर्वेषामपि देहिनां तदर्थमेव सकलं जगदेतचराचरम् कृष्णमेनमेहि तमात्मानम् अखिलात्मनां जगद्धिताय सोऽप्यत्र देही वा भाति माया वस्तुतो जानतामत्र कृष्णं स्नास्तु चरिष्णु च भगवद्रूपमखिलं नान्यद्वस्त्यु किञ्चन सर्वेषामपि वस्तूनां भावार्थो भवतः स्थितः तस्यापि भगवान् कृष्णः किमदत्वस्तुरूप्यतां समाश्रिता ये मदपल्लवप्लवं महत्पदं पुण्ययशो मुरारे भवाम्बुधिर्वत्सपदं परं पदं यत् विपदां न तेषाम् एतत्ते सर्वमाख्यातं यत् पृष्ठोऽहमिव त्वया यत् कौमारे हरिकृतं पौगण्डे परिकीर्तितम् एतत्स्वद्विश्चरितं मुरारेरर्घादनं साध्वलचेमनं चाव्यक्ते तरदरूपजोर्वभिष्टं शृण्वन्नेति नरोऽखिलार्थान् एवं विहारैः कौमारं जहतुर्व्रजे निरायने सेतुबन्धैर्मकरोत्प्लवनादिभिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे ब्रह्मस्तुतिर्नाम चतुर्दशोऽध्यायः। वृन्दावन बिहारी लाल जी की जय। अथ पंचदशोऽध्यायः। श्रीशुकवाच ततस्य पौगण्डवयाश्रितो व्रजे बभूवस्तुतौ पशुपालसम्मतौ गाशारयन्तो सखभिः समं पदैर्वृन्दावनं पुण्यमतीव चक्रतुः तन्माधवो वेणुमुदीरयन् वृतो गोपैर्गणद्भिर्षवसो बलान्विता पशून् पुरस्कृत पशव्यमाविशद्विहर्तु कामः कुसुमाकरं वनम् तन्मञ्जुघोषालिमृगद्विजयाकुलं महन्मना प्रख्यपयः सरस्वता वातेन जुष्टं शतपत्रगन्धिना निरीक्षरन्तं भगवान् मनो दधे
सतत्र तत्रारुणपल्लवाश्रिया फलप्रसूनोरुभरेण पादयो स्पृशशिखान् वीक्ष्य वनस्पतीन्मुदा स्मयन्निवाहाग्रजमादिपुरुषा श्रीभगवानुवाच अहो अमी देववरामरार्चितं पदाम्बुजं ते सुमना फलार्हणम् नमन्त्युपादाय शिखाभिरात्मनस्तमोपत्यैतरुजन्म यत्कृतम् एते अलिनस्तव यशोऽखिललोकतीर्थं गायन्ते आदिपुरुषानुपदं भजन्ते प्रायो अमी मुनिगणा भवदीयमुख्या गूढं वनेऽपि न च हन्त्यनघात्मदैवम् नृत्यन्यमीशिखिनीड्यमुदाहरिण्यः कुर्वन्ति गोपीवत् प्रियमीक्षणेन सूक्तैस्य कोकिलगणाग्रहमागताय धन्यावनौकसीयान् हि शतां निसर्गः धन्येऽयमद्य धरणी तृणभिरुधस्त्वत्पादस्पृशोद्रुमलता करजाभिवृष्टा नद्योदयं खगमृगा सदयावलोकैर्गोप्योऽन्तरेण भुजयोरपि यत्स्पृहा श्रीः श्रीशुकुवाच एवं वृन्दावनं श्रीमत्कृष्णा प्रीतमनापसून् रेमे सञ्चारयन्नद्रे सरिद्रोधस्सुनासानुगः क्वचित् गायति गायत्सु मदान्धालिस्वनुव्रतैः उपगीयमानचरितसृग्भिः सङ्कर्षणान्वितः क्वचिच्च कलहंसानाम् अनुकूजति कूजितम् अभिनृत्यन्ति नृत्यन्तं वर्हिणं हासयन् क्वचित् मेघगम्भीरया वाचा नामभिर्दूरगान् पशून् क्वचिदावयति प्रीत्या गोपालमनोज्ञया चकोरक्रञ्चोकचक्राः भारद्वाजांशवर्हिणः अनुरोति स्म सत्त्वानां भीतवद्व्याघ्रसिंहयोः क्वचित् क्रीडापरिश्रान्तं गोपोत्सङ्गोपबर्हणं स्वयं विश्रमयत्यार्यं पादसंवाहनादिभिः नृत्यतो गायतः क्वापि बल्लगतो युध्यतो मिथा गृहीतहस्तौ गोपालहंसन्तौ प्रशंसतु क्वचित् पल्लवतल्पेषु नियुद्धश्रमकर्षिता वृक्षमूलाश्रयाः शेते गोपोत्सङ्गोपबर्हणा पादसंवाहनं चक्रुः केचितस्य महात्मनः अपरे हतपाप्मानो व्यजनैः समविजयन् अन्ये तदनुरूपाणि मनोज्ञानि महात्मना गायन्ति स्म महाराज स्नेहक्लिन्नधिया शनैः एवं निगूढात्मगतिसमाया गोपात्मजत्वं चरितैर्विडम्बयन् रेमे रमालालितपादपल्लवोर्ग्राम्यै समं ग्रामवधीशचेष्टितः श्रीरामा नाम गोपालो रामकेशवयो सखा सुबलस्तोककृष्णाद्या गोपा प्रेम्णेदमब्रुवन् राम राम महाबाहो कृष्णदुष्टनिबर्हण इतो अविदूरे सुमहद्वनं तालानिसङ्कुलम् फलानि तत्र भूरिणि पतन्ति पततानि च सन्ति कित्ववरुद्धानि धेनुकेन दुरात्मना सोऽतिवीर्योऽसुरो राम हे कृष्ण कररूपधृक् आत्मतुल्यबलैर्ज्ञातिभिर्बहुभिर्वृता तस्मात् कृते नराहारात् भीतैर्निर्मित्रहन् न सेव्यते पशुगणैः पक्षिसङ्घैर्विवर्जितं विद्यन्ते भुक्तपूर्वाणि फलानि सुरभीणि च एष वै सुरभिर्गन्ध्यो विशुचीनो अवगृह्यते प्रयक्षतानि नः कृष्णा गन्धलोभितचेतसां वाञ्छास्ति महती राम गम्यतां यदि रोचते
एवं सुहृद्वचा श्रुत्वा सुहृत्प्रियचिकीर्षया प्रहस्यजगमतुर्गोपरिवृतौ तालवनं प्रभो बला प्रविश्य बाहुभ्यां तालान् सम्परिकम्पयन् फलानि पातयामास मतङ्गजैवौजसा फलानां पततां शब्दं निशम्यासुरराशवा अप्यधावत् क्षितितलं सनगं परिकम्पयन् समेत्य तरसा प्रत्यगद्वाभ्यां पद्माम्बलं बले नियत्यो रसिका शब्दं मुञ्चन् पर्यसरत्कला पुनरासाद् संरब्ध्य उपक्रोष्टा परागस्थिता चरणावपरौ राजन् बलाय प्राक्षिभद्रुषा शतं गृहीत्वा प्रभदुर्भ्रामयित्वैकपाणिना चिक्षेप तृणराजाग्रे भ्राणत्यक्तजीवितम् तेनाहतो महातालो वेपमानो बृहच्छिरा पार्श्वस्थं कम्प्यन् भग्नं सहसान्यं सोऽपि चापरम् बलस्य लीलयोत्सृष्टकरदेहहताः तालाश्च कम्पिरे सर्वे महावातेरिता इव नैतच्चित्रं भगवति अनन्ते जगदीश्वरे ओतप्रोतमिदं यस्मिन् तन्तुस्वङ्गं यथा पटा तथा कृष्णं च रामं च ज्ञातयो धेनुकस्य ये क्रोष्टारोभ्य द्रवन् सर्वे संरब्धा हतबान्धवा तांस्तानापततः कृष्णो रामस्य नृपलीलया गृहीतपश्चात् शरणान् प्राहिणो तृणराजसु फलप्रकरसङ्कीर्णं दैत्यदेहैर्गतासुभिः राजभूः सा तालाग्निर्घृणैरिव नभस्थलम् तयोस्तत्संहतकर्मणि साम्य विबुधादयः मुमुचुः पुष्पवर्षाणि चक्रुर्वाद्यानि तुष्टुः अथ तालफलान्यादनमनुष्याः गतसाध्वसाः तृणं च पशवश्चेतुर्हर्तधेनुककानने कृष्णः कमलपत्राक्षा पुण्यश्रवणकीर्तनास्तु यमानोऽनुगैर्गोपरिसाग्रजो व्रजमाव्रजत् तं घोरजस्फुरितकुन्तलवर्ध्यवर्यवन्यप्रसूनरुचिरेक्षणचारुहासं वेणुं गणन्तमनुगैरनुगीतकीर्तिं गोपो दिदृच्छितृशोऽभ्यगमन् समेता पीत्वा मुकुन्दमुखसारगमक्षिभृङ्गैस्तापं जरुर्विरहजं व्रजयोषितोनि तत्सकृतिं समधिगम्य विवेशगोष्ठं सव्रीडहासविनयं यदपाङ्गमोक्षम् तयोर्यशोदारोहिण्यौ पुत्रवत्सलेः यथा कामं यथा कालं व्यधत्तां परमाशिषा गत्वा ध्वानाश्रमौ तत्र मज्जनोन्मर्दनादिभिः निविं वसित्वा रुचिरां दिव्यस्त्रगन्धमण्डितौ जनन्युपहृतं प्रास्य स्वादवन्नमुपलालितौ संविश्य वरशय्यायां सुखं सुसुपतुर्व्रजे एवं सा भगवान् कृष्णो वृन्दावनच्चरः क्वचित् ययौ रामव्रते राजन् कालिन्दीं सखीभिर्वृतः अथ गावस्य गोपास्य निदाघातपीडिताः दुष्टं जलं पपुस्तस्यास्त्रसारता विषदूषितम् विषाम्भस्तदुपस्पृश्य दैवोपहत चेतसा निपेतुर्व्यसवः सर्वे सलिलान्ते कुरुद्वः वीक्ष्यतान् वै तथा भूतान् कृष्णो योगेश्वरेश्वरः ईक्षामृतवर्षणया स्वानाथान् समजीवयत् ते सम्प्रति तस्मृतया समुत्थाय जलान्तिकात् आसन् सुविस्मिताः सर्वे वीक्ष्यमाणा परस्परम्
अन्वमंसत् तद्राजन् गोविन्दानुग्रहेक्षितं पीत्वा विषं परेतस्य पुनरुत्थानम् आत्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे धेनुकवधो नाम पंचदशोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। बोलिए उमापति महादेव जी की जय। बोलिए पवन सुत हनुमान जी की जय। जय जय श्री सीताराम।